शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य गणेश ऋषिः, महागणपतिदेवता, नानाविधानिच्छन्दांसि, हुमिति बीजं, तुङ्गमिति शक्तिः, स्वाहा शक्तिरिति कीलकम्। श्रीमहागणपतिप्रसादसिद्ध्यर्थे सहस्रनामस्तोत्रपाठे विनियोगः। ध्यानम्। गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम् बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशम् पशुपतिसुतमीशं विघ्नराजं नमामि। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोदानन्दो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुः लम्बकर्णो महाबलः नन्दनालम्पटो भीमो मेघनादो गणं जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घणासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः सकलः संमितामितः कूष्माण्डगणसम्भूतः दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्राह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्थः सिन्धुः सलिलो पूषदन्तभित् उमाङ्ककेळिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः ददृश्य श्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजो मेखली दुर्निमित्तः हृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदसनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेवः स्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपज्ञः शम्भुहास्यभूः। शम्भुतेजः शिवाशोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूः स्वध्वनि भवः। यज्ञकायो महानादो गिरिवर्षः शुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना कुकुप्श्रुतिः। ब्रह्माण्डकुम्भश्चित्वोमफालः सत्यशिरोरुरः। जगज्जन्मलयोन्मेष निमेषोऽज्ञर्कसोमदृक्। गिरीन्द्रैकरदो धर्मः धर्मिष्ठो नाम बृंहितः। ग्रहक्षदसनो वाणी जिह्वो वासवनासिकः। कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलिको तारकानकः। भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोत्कटः। व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्णवोदरः। कुक्षिस्तयक्षगन्धर्व रक्षः किन्नरमानुषः। पृथ्वीकटिः सृष्टिलिङ्गः शैलो रुदग्रजानुकः। पाताळजङ्घे मुनिपत्कालाङ्गुष्ठः त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशाली वियत्केळिसुरोरुहः। सद्भक्तध्याननिगलो पूजावारिनिवारितः। प्रतापे काश्यपसुतो गणको विटपीबली। यशस्वी धार्मिकस्पोजा प्रमदः प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदः ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीः भोगदाभूषितासनः। सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नः सत्यानित्यवतंसितः। सविज्ञनाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृतपाष्णिकः। पीनजङ्गः श्लिष्टजानुः स्थूलो रूपोन्नमत्कटिः। निम्ननाभिः स्थूलकुक्षिः पीनवक्षाः बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदः तुङ्गदक्षदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः। सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। सर्वदैककरः साङ्घी बीजपूरगदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पाशी धृतोत्पलः शाली मञ्जरी भृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान् मुग्धरायुधः। पूर्णपात्रीकम्बुधरो विधूतारिसमूहकः। मातुलुङ्गधरो च्यूतकलिकाधृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरी नाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराह वामाङ्ग रतिकन्दर्प पश्चिमः। आमोदमोद जननः सप्रमोद प्रमोदनः। समेधितः समृद्धश्रेः बुद्धिसिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्गृहे कृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लतोपज्ञो सदोन्निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः। तीव्रा प्रसन्ननयनो ज्वालिनी पालनैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुधारा मनोमोद महाशङ्खनिधिप्रभुः। नमत्वसुमती मौळी महापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशः हृदाश्रयः। ईशानमूर्धा देवेन्द्रः शिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवान्। ऐरावतादि सर्वासा वारणावरणप्रियः। वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः। जया जय परिवारो विजया विजयावहः। अजिताचितपादाब्जो नित्या नित्यावतंसितः। विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः कामः माननी केळिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः। नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सर्वकालिकसंसिद्धिः नित्यशैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्योक्षयो जय्यो अनाथश्च अनामयः। अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः। अनाकारोऽभिभूम्यग्निबलज्ञो व्यक्तलक्षणः। आधारपीठाधारा आधाराधेयवज्जितः। आखुवाहनकेत्वासा पूरकाखुमहारणः। इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीः इक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदळश्यामः इन्दुमण्डलनिर्मलः। इन्द्रप्रिया इडाभागा इडाधाम्नेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतीप्सितः। ईशानमौळिरीशाना ईशानसुत ईशगः। ईषणत्रयकल्पान्तः ईहा मात्रविवर्जितः। उपेन्द्र उडुभृण्मौळिरुडेरकबलिप्रियः। उन्नतानन उत्तुङ्गा उदरस्त्रिदशाग्रणीः। उच्चस्मानुज्ज्वलतनुः पोहदुरासदः। ऋग्यजुस्सामसम्भूति बुद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। स्वभक्तविघ्ननाशश्चासुरद्विट्शक्तिलोपकृत्। मुखाच्छानाविलुप्तश्रीः लूता विस्फोटनाशनः। एकारपीठमध्यस्था एकपादकृतासनः। एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्या ऐहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेषा ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कारा ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्याधुर्यौन्नत्यविग्रहः। सुरनागानामङ्कुशः सुरविद्विषमङ्कुशः। अहः समस्तविसर्गान्तपादेषु परिकीर्तितः। कमण्डलुधरः कल्पः कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारो कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथको कटिसूत्रभृत्। खर्वः खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः। खल्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गज्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुहागमनिरूपितः। गुहासयो गुहाब्धिस्थो गुरुगम्यो गुरुर्गुरुः। घण्टाघर्घरिकामाली घण्टकुम्भो घटोदरः। चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यो छन्दविग्रहः। जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। झुलज्झलोल्लसत्ताना झुङ्कारि भ्रमराकुलः। टङ्कारस्पारसम्रावष्टङ्कारमणिनूपुरः। ठित्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धितः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः। तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरो जङ्गमो जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः। दंष्ट्रालग्नद्विपघटो देवार्थनृगजाकृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदः। परात्परः पशुपतिः पूर्णमोदकसारवान्। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतात्तिनिवारणः। फलहस्तो फनिपतिः फेत्कारफनितप्रियः। बाणाचिताङ्घ्रियुगलो बाणकेलिकुतूहली। ब्रह्मा ब्रह्माचितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मविप्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिः मतिमत्कमलेक्षणः। महाबलो महावीरो महाप्राणो महामतिः। यज्ञो यज्ञपतेर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रवज्रनिवारणः। विश्वबन्धनविष्कम्भधारो विश्वामरप्रभुः। सप्तब्रह्मा समप्राप्यो शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयो शरण्यो शिखरेश्वरः। षट्ऋतुकुसुमस्रग्वी षडाधारो षडक्षरः। संसारवैद्यः सर्वज्ञो सर्वभेषजभेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनो स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनो हव्यकव्यभुक्। हव्यो हुतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपो क्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणीसुरद्रुमः। धर्मप्रदोद्धतः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषज्ञो पुत्रपौत्रदः। मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारसमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषो घटिमुहूर्तकः। प्रहरश्च दिवानक्तः अहोरात्रो अहर्निशः। पक्षो मासायनो वर्षाः युगः कल्पो महालयः। राशिस्तारातिथिर्योगो वारः कर्णांशकः। लग्नो होरा कालचक्रो मेरुः सप्तर्षयः ध्रुवः। राहुर्मन्दः कविज्जीवो बुधो भौमः शशिरविः। कालः सृष्टिः स्थितिर्विश्वः स्थावरो जङ्गमो जगत्। भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षाश्च किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरितः शैला भूतो भव्यो भवोद्भवः। साङ्ख्योपादञ्जलो योगः पुराणश्च श्रुतिः स्मृतिः। वेदाङ्गाश्च सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वो काव्यनाटकः। वैखानसो भागवतो मानुषो पाञ्चरात्रकः। शैवः पाशुपतः कालामुखो भैरवशासनः। शाक्तो वैनायकः सौरो जैनघार्हतसंहिता। सदसद्व्यक्तरव्यक्तः सचेतनरचेतनः। बन्धो मोक्षः सुखो भोगे योगः सत्यानुर्महात्। स्वस्ति हुं रूप षड्रूपा खड्गभृश्च स्वधामयः। स्वाहा रूपः स्रौ षड्रूपो वौ षड्रूपो वषण्मयः। ज्ञानविज्ञान आनन्दो बोधः संवित्समो यमः। एको एकाक्षरो एक एकाक्षरपरायणः। एकाग्रधीरेकवीरा एकानेकस्वरूपधृत्। द्विरूपो द्विभुजो द्व्युक्षो द्विरदो द्विपरक्षकः। द्वैमातुरा द्विवदनो द्वन्द्वातीतः द्वयातिगः। त्रिधामा त्रिकरो त्रेता। त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादि त्रिशक्ति सहस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्ताश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायकरो चतुर्विधः फलप्रदः। चतुरानः सम्प्रीतः चतुर्वर्णाश्रमाश्रयः। चतुर्विधः वचो वृत्ति परिवृत्ति प्रवर्तकः। चतुर्थी पूजन प्रीतो चतुर्थी तिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चता पञ्चकरो पञ्चप्रणवभाविकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः। षडध्वध्वांसविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मनिरतः षट्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डितः। सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तछन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः। सप्तच्छदामोदमदः सप्तछन्दोमुखप्रियः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणः। अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजाननः। अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योष्टावसुवन्द्योष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविः प्रियः। नवनागासनाध्यासी नवनित्यनुशासिता। नवद्वारघनाधारो नवाधारनिकेतनः। नवनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथमहानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गः नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरा महामन्त्रो दशासाव्यापि विग्रहः। एकादशादिरुद्रैः संस्तुत एकादशाक्षरः। द्वादशोत्तण्डदोर्दण्डः द्वादशाङ्कनिकेतनः। त्रयोदशभिधा भिन्न विश्वे देवाधिदैवतः। चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः। चतुर्दशादिविद्याढ्यः चतुर्दश जगत्प्रभुः। साम पञ्चदशो पञ्चदशी सीतांशु निर्मलः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादशौषधिस्रष्टा अष्टादशमुनिस्मृतः। अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः। एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवाधीश चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलातनुः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। पञ्चाशदक्षरश्रेणिः पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तिसः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणिः त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः। अष्टषष्टि महातीर्थक्षेत्रभैरवभावनः। चतुर्नवति मन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतमखः शतपत्रायते क्षणः। शतानीकः शतधृतिः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। दशसाहस्रफणभृत्फणिराजकृतासनः। अष्टाशीतिसहस्रौघ महर्षिस्तोत्रयन्त्रितः। लक्षाधीशः प्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतः चतुर्लक्षप्रकाशितः। चतुराशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकासः कोटिचन्द्रांशुनिर्मलः। शिवभवाध्यष्टकोटिविनायकधुरन्धरः। सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः। इति।